अहोबिले गारुडशैलमध्ये कृपावशात् कल्पितसन्निधानं लक्ष्म्या समालिङ्गित वामभागं लक्ष्मीन्द्रसिंहं शरणं प्रपद्ये। सभायै नमः। 15 दिनात्मिका राष्ट्रीय कार्यशाला भगवद् रामानुजाचार्यैः विरचिते श्री वेदार्थ संग्रह ग्रन्थे अद्य आरभ्यते। प्रारप्सितस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थम् आदौ मङ्गलाचरणं क्रियते। वैदिक प्रार्थनां कर्तुम् अहम् अनुरुन्धे कलाशाला पक्षतः कार्यशालायाः संयोजकवर्यान् श्री उवे श्रीधराचार्य महाभागान्। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तस्तनूभिः यजेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। हरि ओम। धन्यवादाः। अनन्तरं स्वागतभाषणं विधातुम् अहं कलाशालापक्षतः अनुरुन्धे अस्माकं प्रांशुपालवर्यान् डॉक्टर एस वरदगोपालकृष्ण महाभागान्। श्रीमते लक्ष्मी नृसिंह परब्रह्मणे नमः। श्रीमते श्रीवन षडगोप श्री श्रीरंग षडगोप यतीन्द्र महादेशिकाय नमः। श्रीमते श्रीवन षडगोप श्री वीरराघव षडगोप यतीन्द्र महादेशिकाय नमः। श्रीमते श्रीवन षडगोप श्री वेदांत देशिक यतीन्द्र महादेशिकाय नमः। श्रीमते श्री लक्ष्मी नृसिंह दिव्य पादुका सेवक श्रीवन षडगोप श्री नारायण यतीन्द्र महादेशिकाय नमः। श्रीमते श्रीवन षडगोप श्री रंगनाथ यतीन्द्र महादेशिकाय नमः। नमः सभायै। इदानीम् अद्यारभ्य अस्माकं अगोबिलमठीय मधुरान्तस्थ अगोबिलमठीय आदर्श संस्कृत कलाशाला पक्षतः वेदार्थ संग्रहे तत्र राष्ट्रीय संगोष्ठी कार्यक्रमः प्रचलिष्यति। तदर्थम् अद्य प्रथमसत्रे अद्य आध्यक्षम् अलङ्कृत्य एवं तत्र अनुग्रहभाषणेन अस्माकं तत्र अनुग्रहं कर्तुं तत्र आगतवद्भ्यः प्रसिद्धपण्डितवर्येभ्यः अगोबिलमठीय आस्थान विद्वद्वरिष्ठेभ्यः श्री चतुस्शास्त्र पंडितेभ्यः सोगहर्तृ श्री पंडित रामानुजाचार्येभ्यः सुस्वागतं स्वागतं तत्र व्याहरामः। एवमेव अद्य आध्यक्षम् अलङ्कृत्य अस्मान् तत्र अनुगृहीतुं तत्र आगतवताः सन्ति प्रसिद्ध विद्वांसः आण्डवन् आश्रम आस्थान विद्वांसः केन्द्रीय संस्कृत विश्वविद्यालये मीमांसा विभागाध्यक्षाः श्री टी.एस. नारायणन् महाभागाः। तेषां कृते वयं तत्र सुस्वागतं स्वागतं वाचं व्याहरामः। एवमेव अद्य तेषां सान्निध्ये तत्र ये तत्र अत्र आन्लैन् माध्यमेन तत्र अस्मान् तत्र स्वसम्भाषणेन अनुगृहीतुं आगतवन्तः प्रसिद्धपण्डिताः तेषां सर्वेपि अस्माकं कलाशाला पक्षतः सुस्वागतं स्वागतं व्याहरामः। नमः सभायै। धन्यवादाः। एवम् अधुना अध्यक्षाः सम्प्रार्थ्यन्ते कलाशाला पक्षतः स्वीय अनुग्रहभाषणेन अस्मान् अनुगृह्णन्तु इति। यस्याभवद्भक्तजनार्त्यहन्तु पितृत्वमन्येष्वविचार्यतूर्णं स्तम्भेऽवतारस्तमनन्यलभ्यं लक्ष्मीनृसिंहं शरणं प्रपद्ये। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दैहिकसिन्धो रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि प्रपद्ये। निरवद्यानां निषद्यां गुणसम्पदां शरणं भवभीतानां षठकोपमुनीश्वरम्। श्रीरङ्गेशदीन्दुनाकरुणयासौ स्यादिति प्रेक्षितं ख्यातश्रीनरसिंहकार्यजमुनेत्पादाम्बुजेन्दिरं दान्तिक्षान्तिदयादिभिः शुभगुणैर्भान्तं बुधाग्रेसरं श्रीमद्रङ्गशठारियोगिनृपतिं श्रेयोनिधिं संश्रये।
श्रीमते शिवषडकोप श्री वीराविदेशिकाय नमः। श्रीमते शिवषडकोप श्री वेदांतेशिकाय नमः। श्रीमते श्री लक्ष्मी स्मृतिपादका सेवक शिवषडकोप श्री नारायणेति महादेशिकाय नमः। श्रीमते शिवषडकोप श्री रंगनाथेति महादेशिकाय नमः। महदिदं प्रमोदस्थानं यत् श्रीमद्भिः जगद्विख्यात वैभवैः श्रीवंशटकोप श्री श्रीरंग चटकोपीन्द्र महादेशिकैः प्रारब्ध एषा कलाशाला वेद प्रबंध शास्त्र अभिवृद्ध्यर्थं पाठनार्थं प्रारब्ध अद्यापि तस्मिन् पथे तस्मिन् मार्गे अग्रेसरमस्ति। बहूनां पंडितानाम् आकरभूमिरासीत्, अद्यापि तस्य कार्यम् अनुवर्तते इति श्रुत्वा ज्ञात्वा पूर्वं मम सन्तोषं व्याहरामि। अन्यच्च अस्मिन् सन्दर्भे अस्य ग्रन्थस्य विषये किञ्चित् अस्माभिः विशेषेण अवधेयं विद्यते। श्रीमद् भगवद्रामानुजाचार्यैः नवग्रन्थाः नवमणयः इव रचिताः इति प्रसिद्धाः सन्ति। तेषु ब्रह्मसूत्रम् अधिकृत्य ग्रन्थत्रयं तैः विरचितमस्ति। गीतायाः भाष्यमपि विरचितम्। उपनिषदां विषये तैः साक्षात् व्याख्या न कृता। उपनिषद्भाष्यं तावत् शंकराचार्यैः कृतमस्ति, मध्वाचार्येण कृतमस्ति। दर्शनस्थापकैः प्रस्थानत्रयेपि ग्रन्थाः निर्मीयन्ते इति सामान्या पद्धतिरस्ति। तदनुसारं विशिष्टाद्वैते उपनिषदां व्याख्या भगवद्रामानुजाचार्यैः साक्षात् न विहिता, अपि तु तत्कार्यं नामान्तरेण रूपान्तरेण अस्मिन् ग्रन्थे वेदार्थसङ्ग्रहे तैः कृता विद्यते। तत्र तेषाम् एक प्रधानधारणा विद्यते। विशिष्टाद्वैते अस्मिन् सम्प्रदाये केवलं वेदान्तानामेव प्राधान्यम् इति नास्ति। यद्यपि वेदानां शिरस्थानीयम् उपनिषदिति सर्वत्र उच्यते, अस्माभिरपि अङ्गीक्रियते, तत्रापि तत्र वैमत्यमस्ति इति सामान्यतः जनानां मनसि भाति। वेदान्तस्य प्रतिपाद्यविषयः अन्यः, वेदस्य कर्मकाण्डस्य अन्यो विषयः, तयोः भेदोऽप्यस्ति विरोधोऽप्यस्ति इति केषाञ्चन धारणा विद्यते। तन्नास्ति इति अस्मत् सिद्धान्ते तत् प्रतिपादितमस्ति भगवद्रामानुजाचार्यैः। श्रीमती भाष्येपि तैः स्वाध्यायः अध्येतव्यः इति श्रुतेः व्याख्यान अवसरे तैरुक्तम्। अधीत सांग सशिरस्क वेदस्य अधिगत अल्पास्थिरफल केवल कर्मज्ञानतया संजात मोक्षाभिलाषस्य अनन्तस्थिरफल ब्रह्मजिज्ञासा हि अनन्तरभाविनी इति ब्रह्मजिज्ञासायाः विषये जिज्ञासा न केवलम् उपनिषदामध्ययनेन भवति, वेदाध्ययनेनैव क्रमशः भवितुम् अर्हति। पूर्वकाण्डस्य अध्ययनात् तत्रत्य फलानाम् अल्पत्वम् अस्थिरत्वं ज्ञात्वा अनन्तरं स्थिरस्य अनन्तफलस्य कृते तेषामेव वेदानाम् उत्तरभागस्य ज्ञानकाण्डविषये उपासनविषये प्रवृत्तिर्भवति इति समीचीनतया तैः निरूपितम्। अतः यदि करणीयं वेदानामेव भाष्यं विधेयं स्यात् तर्हि ग्रन्थस्य बाहुल्यं भविष्यति इति मत्वा तैः एवं कृतं। वेदान्तार्थसङ्ग्रहः इति नोक्तं, वेदार्थसङ्ग्रहः इत्येव नाम कृतमस्ति। यद्यपि उपनिषदाम् अर्थव्याकरणार्थम् प्रतिपादनार्थमेव रचितमेतत्, तत्र नाम्नि केवलम् उपनिषदां तत्र निवेशो न कृतः। तैः वेदार्थसङ्ग्रहः इत्येव तत्र पूर्वोत्तरकाण्डयोः विरोधो नास्ति। अन्यच्च उभयोरपि अस्माकं ग्राह्यता विद्यते। तत्तस्य स्थानं पृथक् भवति तावदेव। अपि तु कर्म अनुगृहीतात् ज्ञानात् अपवर्गप्राप्तिः। तत्र कर्मणां स्वाध्याय वर्णाश्रमधर्मादीनाम् अवश्य अनुष्ठेयता अस्ति, तेषां विरोधो नास्ति, तेषाम् अनुग्राहकत्वमपि भवति इत्यादि तैः सम्यक् तत्र प्रतिपाद्यते। अन्यच्च अंशः अत्र अवश्यम् अवधेयः। सामान्यतया उपनिषदां प्रत्येकं ईशकेन कठप्रश्नमुण्डकमाण्डोक्य तैत्तिरीय छान्दोग्य इत्यादि क्रमशः भाष्यं करणस्थाने तैः तेषां विभागः सम्यक् कृतः। विषयविभागेन सर्वास्वपि उपनिषत्सु यद्यदुच्यते तत्र तैः सम्यक् विभागः कृतोऽस्ति। यथा कारणवाचिन्यः वेदवाचः इति सामान्यतया तैः स्वीक्रियते। एतत्तु कर्मकाण्डेपि विद्यते। तैः बहुत्र प्रदर्शितं
अस्माकं तैत्तिरीय उपनिषदि याज्ञिक उपनिषद् इति नाम भवति। अम्भस्य पारय इति प्रारभ्य अन्यैः महानारायण उपनिषद् इत्यपि तस्य नाम क्रियते। तत्र एकः मन्त्रः आयाति, अभ्यसम्भूतः हिरण्यगर्भ इत्यष्टौ इत्यायाति। अभ्यसम्भूतः इति भागः तैत्तिरीयशाखायाम् आरण्यके विद्यते। हिरण्यगर्भ इत्यष्टौ इति संहितायां विद्यते, तैत्तिरीयसंहितायां विद्यते। अपि तु तयोरपि ब्रह्मप्रतिपादकत्वम् अस्मिन् अनुवाके उच्यते इति आचार्यैः, भगवद्रामानुजाचार्यैः एतत् प्रदर्श्यते। कस्मै देवाय हविषा विधेम इति श्रुतौ संहितायां दृश्यते। हिरण्यगर्भसमवर्तताग्रे भूतस्य जातः पतिरेकः आसीत् इति। तस्मिन् अनुवाके कश्चन विशेषः आचार्यैः स्वीकृतः। उपनिषदि उद्धृतः हिरण्यगर्भ इत्यष्टौ इति। अष्टौ मन्त्राः सन्ति। हिरण्यगर्भसमवर्तताग्रे इत्यारभ्य भवति। तेषु अष्टसु मन्त्रेषु त्रिवारम् एकः इति शब्दः प्रयुक्तोऽस्ति। भूतस्य जातः पतिरेक आसीत् इति प्रथममन्त्रे दृश्यते। भूतस्य जातः, सर्वभूतजातस्य एक एव पतिरस्ति इति तत्र तस्मिन् मन्त्रे दृश्यते। पतिशब्दस्य शेषित्वमर्थः इति आचार्यैः व्याख्या कृता अस्ति। अनन्तरम् एक इद्राजा जगतो बभूव इति उत्तरस्मिन् मन्त्रे एक इद् राजा जगतः बभूव इत्युच्यते। तत्र नियन्तृत्वरूपं तत्र राजशब्दः तत्र ब्रह्मणि प्रयुक्तोऽस्ति। अनन्तरम् अन्तिमे मन्त्रे यो देवेष्वधिदेवैकासीत् कस्मै देवाय हविषा विधेम इत्यस्ति। हिरण्यगर्भसूक्ते त्रिवारम् एकशब्दः प्रयुक्तः ब्रह्मविषये अंशत्रयं ज्ञापयितुं। सदाधारपृथिवीन्द्यामुते माम् इति प्रथममन्त्रे तत्र आधारत्वम् उक्तं, नियन्तृत्वम् उक्तं, शेषित्वम् उक्तम्। एतत् तृतीयं मिलित्वा आचार्यैः शरीरलक्षणं कृतं। श्रीमती भाष्ये यथा शरीरलक्षणं कृतं तैः एकस्मिन्नेव सूक्ते लभ्यते। एतद् उपनिषदि उद्धृतमस्ति, यद्यपि उपनिषदि न अन्तर्गतः। तैः एतदपि विवृतम्। अस्य विशेषः एवं भवति, अस्य मन्त्रस्य पदपाठोऽस्ति। अतः सस्वरं पदपाठेन साकं वयम् अर्थनिर्णयं कर्तुं शक्नुमः। अस्माकं तु उपनिषद्दिपि सर्वं विद्यते। तैत्तिरीयशाखायां, संहितायां, ब्राह्मणे, आरण्यके, उपनिषदि च चातुस्वर्यं सर्वत्र दृश्यते। तथापि सर्ववेदसाधारणत्वेन यदि गृह्येत, सामान्यतया संहितायामेव सस्वरत्वं दृश्यते, तदत्राप्यस्ति। अतः शरीरलक्षणम् अस्माकं प्रधानभूतं प्रतितन्त्रमस्ति विशिष्टाद्वैते। तस्य लक्षणं यस्य चेतनस्य यद्द्रव्यं सर्वात्मना स्वार्थे नियन्तुं धारयितुं च शक्यं तच्छेषदैकस्वरूपं च तत्तस्य शरीरम् इति आचार्यैः भाषितं। तस्य आधारभूतत्वेन उपनिषदः गृहीत्वा संहितायां यद्विवृतं सपदपाठं तदेव आचार्यैः आदृतमस्ति। एवं रूपेण यथा उपनिषत्स्वपि प्राथम्यम् ईशावास्य उपनिषदः भवति, तस्य कारणं वेदान्तदेशिकैरुक्तं। साम्हित्युपनिषद् एतत् संहितागता उपनिषद् भवति। राजसने संहितायाम् अन्तिमाध्यायरूपेण ईशावास्यम् अस्ति। अतः सिद्धोपायः स्फुरति पुरुषः वाजिनां संहितान्ते इति तैः भाष्ये उक्तमस्ति। वेदान्तदेशिकानाम् ईशावास्योपनिषद् भाष्ये अस्य प्राथम्यम् इतः सञ्जातं संहितायाम् अस्ति इति कृत्वा तस्य पदपाठादिकम् अस्ति इति। अतः वेदे ज्ञानकाण्ड कर्मकाण्ड इति विभागः, तयोः विरोधः इति न मन्तव्यम्। वेदस्य समग्रस्य यथा भगवता उक्तं, वेदैश्च सर्वैरहमेव वेद्यः इति अशेषैः वेदवाक्यैः सर्वे वेदा यत्पदमामनन्ति इति कठोपनिषद्यपि दृश्यते। अतः उपनिषदां सिद्धान्तः एषः, वेदाः समग्रतया भगवन्तमेव ब्रह्मैव प्रतिपादयन्ति। तस्य च सगुणत्वमस्ति, उभयलिङ्गत्वमस्ति, जगत्कारणत्वमस्ति, एवं बहु विशेषाः यद्यदुपनिषदि श्रूयते। तेषां च निर्गुणवादिनीनाम्, ऐक्यवादिनीनाम्, एवं अभेदवादिनीनामपि विरोधो यथा न स्यात् तथा तैः अस्मिन् ग्रन्थे विवृतोऽस्ति। अन्यस्य विशेषः वेदार्थसङ्ग्रहे यथा शाङ्कर अद्वैतमस्ति तथैव भास्कर अद्वैतस्य, यादव अद्वैतस्य च विमर्शं कृत्वा तैः सिद्धान्तः स्थाप्यते। उभयोरपि कर्मज्ञानविषये समुच्चयः कस्यचिदिष्टः, कस्यचित् प्राधान्यमिष्टम्। अस्माकं तु तद् अनुगृहीतं ज्ञानमिष्टम् उपायत्वेन। अपि तु तत्सर्वं विमृश्यैव अस्मिन् ग्रन्थे आचार्यैः उच्यते। प्रथमश्लोके एकं मङ्गलश्लोकं स्वीयमेकं कृतं, द्वितीयं तावत् यामुनाचार्याणां विषये क्रियते।
तत्र स्पष्टमुक्तम् आचार्यैः जगति विततं मोहनमिदं तमः इति तमसः त्रैविध्यं तत्र उच्यते परब्रह्मैव अज्ञं ब्रह्मपरिगतं संसरति तत् परोपाध्यालीढं विवशम् अशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमः इति अतः त्रिविध अद्वैतस्य त्रिविध तमसः निरासार्थं सिद्धित्रयं विरचितमस्ति यामुनाचार्यैः इति तैः तस्य तेषां प्रणामः क्रियते तेषाम् अनुग्रहपूर्वकं तथा सकलवेदान्तानां वेदविदां प्रक्रिया एवमेव भवति इत्युक्त्वा तत्रापि वेदविदां प्रक्रिया इत्येव आचार्यैः अस्मिन् ग्रन्थे उच्यते वेदान्तविदः अन्ये न भवन्ति वेदविद एव वेदान्तमपि नास्यन्ति अत एव अस्य ग्रन्थस्य वैशिष्ट्यमेवं भवति कर्मज्ञानकाण्डयोः यथा प्रामाणिकरूपेण सम्बन्धोऽस्ति परस्पर उपकारकत्वम् अस्ति तद्विज्ञाप्य तद्वारा उभय अविरोधेनैव उपनिषदां यत् कार्यं तदस्मिन् उपनिषद्भाष्येन यत् कार्यं तदस्मिन् ग्रन्थे आचार्यैः सम्यक् निवेशितमस्ति गहना जटिला च गतिरस्ति अस्य ग्रन्थस्य अवगतिः सुलभा न भवति तदपि ज्ञापयति बहुत्र मीमांसा न्यायादिकं तत्र उद्धृत्यैव सूत्राण्यपि उद्धृत्य ते तत्र निर्वहन्ति एवमेव अर्थस्वीकार्यः इति अन्यच्च भगवतः स्वरूप रूप गुण विभूत्यादिकं सर्वं वेदेभ्यः उपनिषद्यपि यथा सिद्ध्यति तथा तैः तत्र निगमितं विद्यते अन्ततो गत्वा भगवतः कैङ्कर्यमेव परमपुरुषार्थत्वेन ते साधयन्ति बहु रोचकतया तैरुक्तं लोके सामान्येन सेवा प्रवृत्तिराख्याता तस्मात् तां परिवर्तयेत् इत्युच्यते अपि तु असेव्यसेवाविषया सा अपि तु सेव्यस्य सेवाविषये परमसेव्यः भगवान् भवति इति कृत्वा तस्य सेवा तावत् प्रबुद्धस्य सुखायते इति तैरुक्तं यत्र असेव्यसेवा भवति तद्विषये स्ववृत्तित्वम् उक्तम् इति तु सत्यम् अपि तु परमसेव्यस्य भगवतः बृहत्ते विष्णो सुमतिं भजामहे इति श्रुतिर्वक्ति भज सेवायाम् इति धातुः भज धातुः श्रुतो भगवद्विषये बृहत्ते विष्णो सुमतिम् इत्यत्र सुमज्जानये विष्णवे ददाशति इति पूर्वमुक्तम् अतः अस्मिन् ग्रन्थे आचार्यैरपि भगवतः सलक्ष्मीकस्य उद्देश्यत्वमस्ति तस्य उभयोः दिव्यदम्पत्योरेव कैङ्कर्यकरणं परमपुरुषार्थः इति तैः सम्यक् विवृतं तच्च श्रीश्चते लक्ष्मीपत्न्यौ इत्यादि अस्य यशानादिगतो विष्णुपत्नी इत्यादि उद्धृत्यैव तैः स्थापितं विद्यते अतः सिद्धान्तस्य समग्रस्य उपनिषदां परमतात्पर्यभूतत्वम् अस्मिन् ग्रन्थे कर्मकाण्डस्यापि अत्र अन्वयम् अनुमतिं च प्रदर्शयन्तः वेदार्थसङ्ग्रहनाम्ना उपनिषदाम् अर्थसङ्ग्रहम् आचार्याः कृतवन्तः इति तेषां तावत् उपनिषत्प्रस्थानस्य व्याख्या न कृता इति दोषः न लगति एवं रूपेण सिद्धान्ते तदनुसृत्य अनन्तरकालिकैः रङ्गरामानुजमुनिभिः प्रतिपदम् उपनिषदां भाष्यमपि अनन्तरं विवृतमस्ति यद्यपि भाष्यकारैः न कृतम् इति न मन्तव्यम् इत्यर्थं मया एतदत्र किञ्चित् उक्तं विद्यते उपनिषदाम् अभिप्रायः समग्रस्य वेदस्य यथा अविरोधेन कस्यापि अप्रामाण्यं न स्यात् तथा तैः सम्यक् विवृतम् अस्य अवश्यं प्रतिपङ्क्तिपठनम् अपेक्षितं विद्यते तत्र च त्रयः प्रसिद्धाः विद्वांसः अत्र चिताः इति पञ्चदिनेषु प्रथमतः मीमांसकाः TSR नारायणाचार्याः ते अस्मिन् वेदान्तकार्ये बहु तत्र परिश्रमं कृतवन्तः प्रसिद्धाश्च सन्ति सम्यक् पाठयन्ति च द्वितीयं तावत् काणिम्बाकं मधुसूदनाचार्याः ते न्यायशास्त्रे ते च द्वितीय अंशे पाठयिष्यन्ति अन्ते नावल्पाकं वरदाचार्य वासुदेवाचार्यैः पाठ्यते इति कार्यक्रमः दृष्टः मया किञ्चित् निवेदनीयमस्ति कलाशालानाम् अध्यापकानां कृते यद्यपि अस्माभिः एवं बहुश्रुतेभ्यः बहु अस्माभिः श्रोतव्यं ज्ञातव्यम् एतदपेक्षितं विद्यते तथापि क्रमशः अस्य लाभः अस्माकम् आचार्यैरेव अध्यापकैरेव ईदृशकार्यक्रमाः अग्रे स्वयं चालनीयाः भवेयुः अन्यच्च अस्मदीयानाम् अध्यापकानाम् अन्यत्रापि यथा बहुमतिः स्यात् अन्येषां कार्यक्रमेषु एते गत्वा विशिष्टाद्वैतस्य सम्यक् प्रभावी शैल्या प्रतिपादनं कर्तुं प्रभवेयुः तथा येषां सम्यक् उपयोगं कुर्युः ईदृशानां बहुश्रुतानां पण्डितानाम् आगमनेन लाभः
अग्रे अस्मत् संस्थायाः अभिवर्धने अत्रत्यानां तत्र एवम् अपेक्षितं भवति, आत्मनैर्भर्यम् अपेक्षितं भवति। सामान्यतः सर्वत्र एतत् दृश्यते लोके, अत्रापि एतद् अपेक्षितम्। अत्रापि जनाः सन्ति, किञ्चित् अधिकं चेत् अन्यतः गृहीतुम् अवश्यं शक्यते, किन्तु सामान्यतया पाठनं सम्यक् तत्र विचारादिकम् अस्माभिः कर्तुं शक्तिः अवश्यं भवेत्। तत्र यदा अस्याः कलाशालायाः प्रारम्भः अभवत् तत्समयेपि गोष्ठीपुरं स्वामिनः आसन्, पुत्तङ्कोटं स्वामिनः आसन्, डी.टी. ताताचार्य इत्यासन्। बहूनां प्रसिद्धविदुषां साहाय्येनैव अत्रत्य छात्राणां कृते उपाध्यायानां कृते बहुधा सौकर्यं कल्पितम् अस्य निर्मापकैः आचार्यैः। अपि तु अग्रे तद् गत्वा एवं सञ्जातं बहूनां बहु सुप्रसिद्धपण्डितानाम् अस्मात् संस्थातः बहु तत्र विख्यातिः लब्धा विद्यते। तदग्रेपि अवश्यम् अभिवर्धताम् इति कामयमानः। मम एतां वाचं अत्र समापयामि। मम च धन्यवादाः अस्य अवकाशप्रदानस्य कृते। नारायणाचार्यान् अवश्यम् अहम् अभिवर्धयामि। ते अस्मिन् विषये अधिकरणसारावळिविषये वेदान्तदीपविषये बहुत्र मया दृश्यते। सम्यक् लेखनचतुराः सन्ति। बहुत्र अस्माभिः विद्वत्सभासु तैः साकं सम्मेलनं सञ्जातमस्ति। बहु सुजनाः सन्ति। भवताम् एतत् सौभाग्यमस्ति, ईदृशाः भवतां कृते अनुग्रहपराः सन्ति। तस्य सम्यक् उपयोगः भवद्भिः अवश्यं स्वीक्रियताम्। कदाचित् अत्रत्य अस्माकं संस्थातः अध्यापकाः अपि तत्र विद्यापीठे वा भवतु अन्यत्र वा भवतु गत्वा यथा उपन्यासं कृत्वा जनान् आवर्जयेयुः तथा भवेयुः इत्याशास्य विरमामि। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। धन्यवादाः अध्यक्षाः। अधुना सम्प्रार्थ्यन्ते अस्माकं न्यायविभाग अध्यापकान् लक्ष्मीनरसिंहमहाभागान् धन्यवादसमर्पणाय। नमः सभायै। अद्य आरभ्य 15 दिनात्मक कार्यशालायाम् अस्याम् उद्घाटन सत्रे अस्मिन् अस्माकम् अनुग्रहं कृतवन्तः वेदवारिधिः रामानुजाचार्याः स्वामिनः। तेषां कृते सर्वेषां पक्षतः धन्यवादान् समर्पयामि। एवं कार्यक्रमेऽस्मिन् अद्य आरभ्य 5 दिनं यावत् वेदार्थसङ्ग्रहस्य अध्यापनं कर्तुं समागताः सन्ति TSR नारायणन् महोदयः। तेषां कृतेपि धन्यवादान् समर्पयामि। एवं इतरेषां च धन्यवादान् सर्वेषां पक्षतः समर्पयामि। धन्यवादः। भवतु धन्यवादः। अधुना कार्यक्रमः आरभ्यते। प्रथमदिन पाठः अधुना आरप्स्यते। पाठाय अहं कलाशालापक्षतः सम्प्रार्थये डॉक्टर TSR स्वामिनः। ते असोसिएट प्रोफेसर डिपार्टमेंट ऑफ मीमांसा नेशनल संस्कृत यूनिवर्सिटी प्रसिद्ध विद्वांसः। ते सम्प्रार्थ्यन्ते स्वीय सौकर्यानुगुणं पाठस्य प्रारम्भं कुर्वन्तु इति। नमः सभायै। अनन्याधीन कल्याणम् अन्यमङ्गलकारणम् जगन्निदानं मद्वन्दं द्वन्द्वं वन्दामहे वयम्। उपवीतिनमूर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तं शरणागतसार्थभागमीडे शिखया शेखरिणं पतिं यतीनाम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। अस्मद्गुरुपरम्परायै नमः। परमविधं सौभाग्यम् अस्माकं भवति यत् अस्मिन् सत्रे वेदार्थ संग्रह अध्यापन रूप सत्रे ममापि दासस्यापि किञ्चित् भागः अनुगृहीतः निर्वाहकैः इति। प्रथमं तेभ्यः प्रणामान् धन्यवादांश्च व्याहरामि। यदुक्तं स्वागतूर् स्वामिभिः वेदवारिधिभिः
वेदार्थसङ्ग्रहः अयं ग्रन्थः, न तु वेदान्तार्थसङ्ग्रहः न वा उपनिषदार्थसङ्ग्रहः। यतः सिद्धान्ते ऐक्यशास्त्रम् अङ्गीकृतम्। एवञ्च ऐक्यशास्त्र्यम् अङ्गीकृतं चेत् पूर्वोत्तरकाण्डयोः ऐकरस्यं वक्तव्यम्। तदर्थम् अत्र अस्मत् सिद्धान्तानुगुणं सर्वमपि यदा ऐकरस्यं प्राप्येत तथा वक्तव्यम् इति कृत्वा वेदार्थसङ्ग्रहः अनुगृहीतः भगवता भाष्यकृता रामानुजाचार्येण। अत्र अयं विशेषः इतरैः सिद्धान्तिभिः तत्तद्वाक्यैकदेशस्वरस इति मुदा कल्पयन्तस्तु मुग्धाः सर्वश्रुत्यैकरस्य प्रणयभिरधरी चक्रिरे तत्त्वविद्भिः इति अधिकरणसारावळौ आरम्भणाधिकरणे अनुगृहीतम् आचार्यैः। अत्र तत्तद्वाक्यैकदेशस्वारस्यं वदन्ति इतरे मत अनुयायिनः। वयं तु सर्वश्रुत्यैकरस्य अनुयायिनः। अतः सर्वासामपि श्रुतीनाम् ऐकरस्यम् अस्माभिः स्थाप्यते। अतः अत्र वेदार्थसङ्ग्रहः इत्ययं ग्रन्थः आरब्धः भगवता रामानुजाचार्येण मुनिना। अत्र साक्षात् ग्रन्थे प्रविश्यते दासेन। प्रथमश्लोकः भवति अशेषचिदचिद्वस्तु शेषिणे शेषशायिने निर्मलानंत कल्याण निधये विष्णवे नमः इति। अत्र मंगलश्लोकः शिष्टाचारसम्मतः स्मृतिसम्मतः श्रुतिसम्मतश्च मंगलाशासनं क्रियते आचार्यैः। अत्र स्वसिद्धान्त उपस्थापनमपि क्रियते आचार्यैः। अत्र तदुक्तम् अशेषचिदचिद्वस्तु शेषिणे शेषशायिने निर्मलानंद कल्याण निधये विष्णवे इति चतुर्थ्यन्त पदानि चत्वारि सन्ति। एतेषु पदेषु अत्र प्राप्यं किं प्रतिपाद्यं किम् इत्ययम् अंशः स्पष्टम् अत्र प्रतिपाद्यते। किमिति नाम सिद्धान्ते ब्रह्म उभयलिङ्गम् इति अङ्गीकृतम्। एवं सिद्धान्ते शरीरात्मभावः अङ्गीकृतः। अनन्तरं नित्यविभूति लीलाविभूतिरूप विभूतिद्वयनाथ उभयविभूतिनाथत्वं भगवतः अङ्गीक्रियते। एवं हेयप्रत्यनिककल्याणैकतानत्वम् अङ्गीकृतम्। अनन्तरम् अत्र प्राप्यं किं प्रापकं नाम उपायः कीदृशः इत्ययं विषयोऽपि अत्र प्रतिपाद्यते। अत्र अशेष चिदचित् वस्तु शेषिणे इत्युक्तम्। शेषिणे इत्यनेन सर्वशेषित्वम् अङ्गीकृतम्। अशेष इत्यारभ्य शेषिणे इत्युक्तं भगवता भाष्यकृता। अत्र अशेष शेषिणे अशेष चिदचित् वस्तु शेषिणे वस्तु शेषिणे चिदचित् वस्तु शेषिणे अशेष चिदचित् वस्तु शेषिणे इति अत्र तावत् एवं पदमुपात्तं भवति। सर्वशेषिणे इत्यर्थः। किमर्थम् एवम् उच्यते इति चेत् इतरेषां पक्षेषु दोषनिरूपणार्थं स्वपक्षे साधुत्वनिरूपणार्थं च एवम् उच्यते इत्यर्थः। अर्थात् अत्र यादवप्रकाशैः एवम् अभिहितम्। चैतन्यं सर्वेषामपि चैतन्यमस्ति, अचेतन इति पदार्थ एव नास्ति। अतः चैतन्यं तस्यापि अस्ति, अचेतनस्यापि चैतन्यमस्ति, परन्तु चैतन्यम् अनुद्भूतं भवति इति ते वदन्ति यादवप्रकाशाः। परन्तु सिद्धान्ते एवं नास्ति। अचेतनस्वरूपम् अन्यदेव, चेतनस्वरूपम् अन्यदेव। एवञ्च चैतन्यवैशिष्ट्यं तावत् अत्र चेतनस्यैव सम्भवति, अचेतनस्य एवं नैव भवति इति। यतः अयं विषयः
विलक्षणत्वादिकरणे आचार्यैः तत्र उक्तं सांख्यमुखेन यादवप्रकाशखण्डनं कृतं तत्र तदिदं यस्य सर्वथा असद्भावं सद्भावं कथयन्ति तत् वन्द्यासुतसमितिषु तज्जननीनां प्रजननशक्तिं ब्रूताम् इति परिहसन्ति आचार्याः। एवञ्च यादवप्रकाशपक्षे एवम् अङ्गीकृतं चैतन्यं सर्वत्रापि अस्ति परन्तु अचेतने नैव उपलब्धम् अनभिव्यक्तम् इति वदन्ति। परन्तु तत् खण्डनार्थम् अत्र अशेष चित् इत्युक्तम्। अचित् इति विभक्तं भवति। एवञ्च चेतनशेषी अचेतनशेषी सर्व अचेतनशेषी सर्वचेतनशेषी इत्येवम् अंशः अत्र अभिहितः इति। अशेष चिदचित् वस्तु इत्युक्तम्। वस्तु इत्यनेन याथार्थ्यम् उच्यते इत्यर्थः। तात्पर्यदीपिकायां वस्तु इति चेत् वास्तविकम् इत्यर्थः। याथार्थ्यम् यथार्थं सर्वविज्ञानम् इति वेदविदां मतम् इति खलु भाष्यकारैः उदाहरणम्। अतः याथार्थ्यं तावत् वस्तुशब्देन उच्यते। तस्मात् अशेष चिदचित् वस्तुशेषिणे इति। अत्र अशेष इति किमर्थम् निःशेष इति वक्तुं शक्यते इति चेत् अत्र हेतुद्वयं भवति। प्रथमं निःशेष इति उच्यते चेत् अथवा सकल इति वक्तुमपि शक्यते। तथापि सकलशब्दः प्रयुक्तश्चेत् तत्र प्रायिकत्वं स्यात्। प्रायिकत्वं स्यात्। प्रायिकत्वनिरासाय अशेष इत्युक्तं। तर्हि निःशेष इति अस्तु इति चेत् अकारः मङ्गलवाची विष्णुवाची अतः अत्र अकारः प्रयुक्तः। अयं विषयः तात्पर्यदीपिकायां सुदर्शनसूरिभिः अनुगृहीतः। अयं विषयः सुधप्रकाशिकायामपि अखिलपूर्णजन्मस्यैव भङ्गादिलीले इत्यत्र अखिल इत्यत्रापि एवम् अनुगृहीतम् आचार्यैः। निखिल सकल इति किमर्थं न प्रयुक्तम् तत्रापि एवमेव निर्वाहः कृतः श्रुतप्रकाशिकायाम्। एवञ्च अत्रापि एवमेव भवति। अशेष चिदचिद्वस्तु शेषिणे शेषशायिने शेषशायित्वं। शेष इत्यनेन सर्वदेश सर्वकाल सर्वावस्थासु शेषत्वमेव यस्य स्वरूपं तत्प्रतिपादितं भवति। अतः शेषशायी भगवान् भवति। शेषशायी इत्यनेन अत्र पत्नी परिजन पारिषदानां सर्वेषामपि ग्रहणं भवति अत्र। यतः उभयविभूतिनाथत्वात् भगवतः एतत् सर्वम् अत्र गृहीतं भवति इत्यर्थः। शेषशायिने इति अन्योपि विषयः अत्र। अयं च ग्रन्थः भगवतः वेङ्कटाचलाधीशस्य पद्मारमणस्य श्रीनिवासस्य पुरतः उपन्यस्तः अयं ग्रन्थः। परन्तु सदु भगवान् तिष्ठन् अस्ति। परन्तु शेषशायिने इति अत्र उक्तं भवति। परं श्रीभाष्ये श्रीरङ्गे श्रीरङ्गनाथस्य पुरतः श्रीभाष्यग्रन्थः विरचितः। तत्र तु ब्रह्मणि श्रीनिवासे इत्यनुगृहीतम्। तत्र बहवः हेतवः स्युः तथापि अयं विषयः नाम दिव्यमङ्गलविग्रहे भेदः दृश्यते परन्तु दिव्यात्मस्वरूपे भेदो नास्ति। भगवतः दिव्यात्मस्वरूपे भेदो नास्ति। दिव्यमङ्गलविग्रहे तु भेदः अस्ति एव। भेदः यद्यपि अस्ति दिव्यात्मस्वरूपे भेदो नास्ति इति कृत्वा सर्वत्र विद्यमानः पर व्यूह विभव आर्ध अर्चासु सर्वास्वपि यः भगवान् अस्ति तस्य स्वरूप रूप विभवेषु प्रवृत्तिषु नैव भेदो अस्ति इति निरूपणार्थम् अशेषचिदचित् वस्तुशेषिणे शेषशायिने इत्यनुगृहीतम्। एवं निर्मल अनन्त कल्याण निधये इत्युक्तम्। निर्मलत्वं नैर्मल्यं
नैर्मल्यं नाम दोषगन्धरहितत्वम् इत्यर्थः। दोषगन्धरहितत्वं हेयप्रत्यनीकत्वम् इति यावत्। एतेन हेयप्रत्यनीकः भगवान् इत्युच्यते। हेयप्रत्यनीकत्वं भगवतः अस्ति इति कृत्वा तन्मात्रमस्तु इति नैव वक्तव्यम्। यतः कल्याणगुणाकरत्वमपि आवश्यकम्। एतद्द्वयमपि अस्ति चेदेव जीवस्यापि तस्यात् हेयप्रत्यनीकत्वं जीवस्य शुद्धात्मस्वरूपस्यापि स्यात्, परन्तु कल्याणगुणाकरत्वं तस्य नास्ति। परमात्मनः एवं नास्ति, उभयमपि अस्ति। अतः अत्र समस्तकल्याणगुणात्मकोऽसौ इत्यादि श्रुतिस्मृतिप्रतिपादित उभयलिङ्गत्वं ब्रह्मणः प्रतिपाद्यते अत्र। अतः निर्मल अनन्तशब्दोऽपि अस्ति। अनन्तशब्दस्य निरूपणेन अर्थपञ्चकाधिकारे आचार्यैः अनुगृहीतम्। इषुक्षयान् निवर्तन्ते नान्तरिक्षक्षितिक्षयात् मतिक्षयान् निवर्तन्ते न गोविन्द गुणक्षयात् इति। अतः भगवतः कल्याणगुणेषु अत्र आनन्त्यमेव अस्ति, बहुत्वम् अस्ति, इयत्ता नास्ति इत्यर्थः। इयत्ता नास्ति। अत एव गुणोपसंहारपादे ब्रह्मविद्यासु कुतः सर्वे गुणाः नैव उपसंह्रियन्ते इति पृष्ट्वा सर्वमपि गुणजातम् अनुसन्धातुम् अल्पज्ञेन उपासकेन नैव कर्तुं शक्यते इति कृत्वा गुण इयत्ता व्यवस्था तावत् तत्र कृता भवति गुणोपसंहारपादे इति सारावळौ आचार्यैः अनुगृहीतम्। एवञ्च अत्र गुण इयत्ता तावत् भगवतः वक्तुं नैव शक्यते। सामान्यतः नैव वक्तुं शक्यते। विद्यासु तु ब्रह्मविद्यासु वक्तुं शक्यते। कुतः? तद् अनुसन्धानार्थमेव। अत एव तत्कृतन्यायोऽपि तत्र उक्तः। तत्कृतन्यायः यथा कृतरस्मिन् लोके पुरुषो भवति तथा इतः प्रेत्य भवति इत्युच्यते। तत्र अयोगव्यवच्छेदो वा अन्ययोगव्यवच्छेदो वा इति आक्षिप्य तत्र समाधिः अभिहितः आचार्यैः। श्रीमद्रहस्यत्रयसारे उपासितगुणादेर्या प्राप्तावप्यपहिष्क्रिया सा तत्कृतुर्नयग्राह्या नाकारान्तरवर्जनम् इति। अर्थात् अत्र दहरविद्या अस्ति। दहरविद्यायाम् 8 गुणाः उपास्यगुणाः भवन्ति। अवगतपात्रत्वं, विजरत्वं, विमृत्यत्वम् इत्यादिकम्। तत्र इमे गुणाः अनुसन्धीयन्ते उपासकेन। तर्हि इमे गुणा एव प्राप्यन्ते वा अथवा भगवतः सर्वेपि गुणाः प्राप्यन्ते वा इति सन्देहः भवति चेत् पूर्वपक्षी अन्ययोगव्यवच्छेद एव। इतरगुणानां प्राप्तिः नैव भवति। ये गुणाः उपास्याः भवन्ति, उपासिताः, ते एव गुणाः प्राप्यन्ते इति पूर्वपक्षी। सिद्धान्ते एवं नास्ति। सिद्धान्ते किमुक्तम्? उपासितगुणादेर्या प्राप्तावपि अबहिष्क्रिया नाम अयोगव्यवच्छेद एव। उपासितगुणानाम् अवश्यं प्राप्तिः भवति, तस्य अयोगः नैव भवति। उपासितगुणादेः अयोगः नैव भवति। तर्हि न आकारान्तरवर्जनम्, इतरेषां गुणानामपि प्राप्तिः अवश्यं भवत्येव। यतः सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्यतेति इत्युच्यते। सर्वान् कामान् सः इत्युक्तम्। काम्यन्ते इति कामाः कल्याणगुणाः इति तत्र भाष्यम्। अतः सर्वेपि कल्याणगुणाः अनेन उपासकेन मुक्तिदशायाम् अनुभूयन्ते इत्युच्यते। एवञ्च सर्वेषामपि गुणानां प्राप्तिः अत्र भवत्येव इति वक्तुम् अशेष चितचिद्वस्तुशेषिणे शेषसायिने निर्मलानन्त अनन्त कल्याण निधये निधिः भवति। निधिः नाम अस्माभिः नैव ज्ञायते। अत्र उच्यते खलु यथा हिरण्यनिधिः इति दहरविद्यायाम् अभिहितम्। गतिशब्दाभ्यां तदा हि दृष्टं लिङ्गं च इत्यत्र। तत्र निधिः भूमौ अस्ति, परन्तु अस्माभिः नैव ज्ञायते। एवं भगवतः कल्याणगुणाकरत्वम् अस्ति,
तद् निधित्वेन अस्ति परन्तु निधिः यावान् भवति इति नैव ज्ञायते अस्माभिः परन्तु तद् शास्त्रमुखेनैव ज्ञेयं भवति तदपि अल्पज्ञेन सर्वम् अवगन्तुं नैव शक्यते अतः निर्मलानन्तकल्याण निधये विष्णवे इति अत्र विष्णवे इत्युक्तं विष्णवे इत्यनेन यौगिकरीत्या स्वीक्रियते चेत् अर्थः स्वीक्रियते चेत् सर्वव्यापकत्वं स्वीक्रियते सर्वव्यापकत्वं यतः विष्णुः व्याप्तिवाची एवञ्च व्याप्नोति इति विष्णुः इत्युच्यते अतः विष्णुशब्दस्य अत्र व्यापकवाचित्वात् अत्र भगवान् सर्वान्तर्यामी अन्तर्बहिश्चितः सर्वं व्याप्य नारायणः स्थितः इत्युक्तः अयं विषयः तत्र अभिहितः अन्तर्बहिश्चितः सर्वं व्याप्य नारायणः स्थितः इति अतः अन्तर्यामित्वम् अत्र उक्तं भवति यतः सर्वशेषिणे इत्युक्तं खलु सदचित् वस्तुशेषिणे इत्युक्तं शेषित्वं च कथं भवति अन्तर्यामित्वे सति भवति इति अन्तर्यामि ब्राह्मणे उच्यते अन्तर्यामि ब्राह्मणे य आत्मनिष्ठन् य आत्मानमन्तरोऽयमेति सदा आत्मा अन्तर्यामि मृतः इत्यस्ति यः आत्मा न वेद इति प्रतीकेन शेषत्वम् उच्यते आत्मनः एवम् आत्मनि तिष्ठन् इत्यनेन भगवतः धारकत्वम् आत्मनः धार्यत्वम् उच्यते एवम् अन्तर्यमयति इत्यनेन भगवतः नियन्तृत्वम् अस्य नियाम्यत्वम् अयं च विषयः न्यायकुलिशे वादिहंसाम्बुवाहैः आत्रेय रामानुजाचार्यैः श्रीदेशिकचरणानाम् आचार्यवर्यैः न्यायकुलिशे अयं विषयः अभिहितः अतः अत्र अस्माकं भाष्ये शरीरलक्षणं यद् उक्तं तत् नैव कल्पितं परन्तु श्रुतिसिद्धमेव तत् श्रुतिसिद्धमेव अत्र अस्माकं भाष्यकारैः परिष्कृतं यस्य चेतनस्य यद्द्रव्यम् इत्यादि श्रीसूक्त्या एवञ्च अन्तर्यामि ब्राह्मणे यदुक्तं तदेव एवम् अन्तर्यामित्वं च अत्र विष्णुशब्देन उच्यते इति एवं यदि रूढ्या विष्णुशब्दः गृहीतः तर्हि रूढिवाची विष्णुशब्दः नारायणवाची इत्यर्थः नारायणवाची इति चेत् देवता पारमार्थ्यं च अत्र उक्तं भवति परदेवता पारमार्थ्यं च विष्णुशब्देन उच्यते तदुक्तं तत्त्वसारे कस्त्वं तत्त्वविदस्मि वस्तु परमं किं तर्हि विष्णुः इति वास्य वरदगुरुभिः एवम् अनुगृहीतं तदपि तत्त्वेदं परतैत्तिरीकमुखत्रय्यन्तसन्दर्शनात् इति अत्र अनुगृहीतं स्वगुत्तूरुस्वामिवर्यैः किमिति नाम वेदार्थसङ्ग्रहः इति आरभ्य अस्माकं सिद्धान्ते केवलं शिक्षावल्ली भृगु आनन्दवल्ली भृगुवल्लीनां मात्रं व्याख्यानं नैव कृतं परन्तु महानारायणोपरितः अपि व्याख्यानं कृतं भाष्यं कृतम् अस्माभिः किमर्थं तत्रापि विष्णुपारम्यं तावत् स्थापितं भवति इति कृत्वैव अतः विष्णुशब्देन एवम् उच्यते परदेवता पारमार्थ्यं रूढ्या योगेन तु अत्र अन्तर्यामित्वं सर्वान्तर्यामित्वं सर्वशेषित्वं सर्वशरीरित्वं च विष्णोः भगवतः स्थाप्यते इत्यर्थः अनन्तरं नमः इति नमः इत्यनेन आचार्यैरुक्तं सर्वं कैङ्कर्यमेव इति तदेव अत्र अहं मद्रक्षणपरः मद्रक्षणफलं तदा नमः इत्युच्यते खलु अयमेव विषयः नमः इत्यनेन अत्र गृह्यते नमः इत्यनेन एवञ्च नमः इत्यनेन उपायोऽपि अत्र उक्तः तत्र उक्तं विनतविविधभूतौ व्रातरक्षैक इत्युक्तम् अत्र तु नमः इत्युक्तं नमः इत्यनेनैव एतत् सर्वं सङ्गृहीतं भवति तस्मात्
अत्रायं विशेषः सिद्धान्ते शरीरात्मभावः विष्णोः पारम्यं विष्णोः प्राप्यत्वं विष्णोः अत्र सर्वान्तर्यामित्वात् सिद्धोपायत्वमपि उक्तं भवति। नमः इत्यनेन उपायत्वमपि अत्र उक्तं भवति, साध्योपायोऽपि अत्र उक्तः। एवं सिद्धान्ते यः यः विषयः अभिहितः प्रतितन्त्रसिद्धान्तत्वेन तत्सर्वम् अत्र अभिहितम्। एवम् इतरेषां पक्षेषु शाङ्करपक्षे चेतन अचेतन स्वरूपैक्यम् अङ्गीकृतम्। अर्थात् चेतन ब्रह्मणोः नाम जीव ब्रह्मणोः स्वरूपैक्यम्, अचेतन ब्रह्मणोः बाधार्थे समानाधिकरण्यम् इत्युक्तं तैः। अतः तत्खण्डनमपि अत्र कृतं भवति इति। अर्थात् सर्वम् आर्थिकमेव। अनन्तरं यादवप्रकाशैः सर्वेषामपि चैतन्यम् अङ्गीकृतं, तदपि अत्र खण्डितं भवति। एवं वस्तुशब्दनिर्देशेन साङ्करैः यदुक्तं मिथ्यात्वं तदपि खण्डितम्। एवम् औपाधिकभेदः भास्करैः उक्तं, तदपि वस्तुशब्दनिर्देशेन खण्डितं भवति। एवञ्च एतत् सर्वखण्डनपुरस्सरं स्वसिद्धान्तस्थापनम् अत्र अनेन श्लोकेन भगवता भाष्यकृता कृतं भवति इति अत्र विज्ञाप्यते। अशेषचिदयद्वस्तु शेषिणे शेषशायिने निर्मलानन्दकल्याणनिधये विष्णवे नमः इति आद्यश्लोकः। आद्यश्लोके अत्र भगवतः मङ्गलाशासनम् अत्र कृतम्। अत्र वस्तुनिर्देशरूपे मङ्गलमपि अत्र कृतं भवति, वस्तु इति शब्दनिर्देशात्। एवं शेषिणे शेषशायिने एवं रीत्या उक्त्वा नमः इति उक्तत्वात् तदपि सर्वेषामपि जीवराशिनाम् अत्र आशीर्वचनमपि उक्तं भवति। भवन्तः नमस्कुर्वन्तु, एवं कुर्वन्तु, एवं कुर्वन्ति चेत् भवद्भिः सर्वं प्राप्यते, एवं रीत्या आशीर्वचनमपि। नमः इत्यनेन प्रणतिः उच्यते इति कृत्वा तदपि अत्र नमस्कारात्मकमपि मङ्गलं कृतं भवति। एवञ्च विघ्नविनाशार्थं शिष्टाचारसम्मतं स्मृतिसम्मतं श्रुतिसम्मतं च मङ्गलाशासनम् अनेन श्लोकेन प्रथमं कृतं भवति। तदनन्तरं द्वितीयश्लोकेन अत्र गुरुवन्दनरूपं मङ्गलाशासनम् अत्र आचार्यैः क्रियते। एतत् श्रौतं भवति। आर्थिकं तु किं भवति नाम अत्र इतर मत प्रतिपादनं तन्मत निरसनं स्वमत स्थापनम् इति। स्वमत स्थापनं यद्यपि पूर्वश्लोके एव कृतं, तथापि इतर निरसनेन स्वमतमपि स्थापितं भवति इत्येतदर्थम् एवम् आरभ्यते। अत्र पश्यन्तु, परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत् परोपाध्यालीढं विवशम् अशुभास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः इति। स हि विजयते यामुनमुनिः इति। अत्र यामुनमुनेः कीर्तनं कृतम्। यद्यपि महापूर्णा एव एतेषां भगवद्भाष्यकृताम् आचार्याः, तदापि यामुनमुनिकीर्तनेन अत्र स्व आचार्यस्य सन्तुष्टिः भवति इति कृत्वा यामुनाचार्यान् स्तौति भगवान् भाष्यकारः। अत्र परं ब्रह्मैव अज्ञम् इत्युच्यते।
अनेन अत्र शाङ्करपक्षे बहवः पक्षाः सन्ति। गूढार्थसङ्ग्रहे अभिनवरङ्गनाथपरकाल यतीन्द्रमहादेशिकैः किमुक्तम्, अद्वैतपक्षे एव बहवः पक्षाः सन्ति इति लघुपूर्वपक्ष समाप्तौ बहुधा वर्णितं तैः। बहवः पक्षाः सन्ति इति। तत्रापि विशिष्य प्रधानपक्षौ विवरणकारपक्षः वामधिकारपक्षः इति द्वौ पक्षौ। अत्र विवरणकारपक्षे ब्रह्म अज्ञानवादः अंगीकृतः, वामधिकारपक्षे जीव अज्ञानवादः अंगीकृतः। अत्र परं ब्रह्मैव अज्ञम् इति विवरणकारेण प्रज्ञानात्मनि प्रकाशात्मयतिः तैः ते एव विवरणकाराः इति वदन्ति। ते पञ्चपादिका इति पद्मपादाचार्यैः विरचितस्य ग्रन्थस्य विवरणम् इति कृतं। तस्मिन् ग्रन्थे प्रकाशात्मयतिना अत्र एवम् अभिहितं, ब्रह्मैव अज्ञानेन पीडितम् इति। अतः ब्रह्मैव जीवरूपेण भवति इति ब्रह्मणि कल्पितम्, अज्ञानेन कल्पितं जीवभावः, कल्पितं जीवजातम् इति तैः उच्यते। तत्र एवम् अयं च बिम्बप्रतिबिम्बवादः इति उच्यते यतैः, बिम्बप्रतिबिम्बवादः इति। एतत् सर्वं तत्त्वमुत्ताकलापे आचार्यैः बहुधा वर्णितं खण्डितं च। अत्र आचार्यैरेव आरम्भणाधिकरणे श्रीभाष्ये स्पष्टं खण्डितं। तदस्तु, अनन्तरं सर्वम् आगच्छति। अत्र परं ब्रह्मैव अज्ञम् इत्युक्तं। परं ब्रह्मैव अज्ञम्, अज्ञानेन पीडितमिति। अतः जरदद्वैतिनः इति विवरणकारपक्षस्यैव ब्रह्मज्ञानवादिपक्षस्यैव जरदद्वैतवादिपक्षः इति व्यवहारः भवति। जीवज्ञानपक्षस्तु वामधिकारैः कल्पितः। उपाधिभेदेन अत्र कल्पितः जीवज्ञानपक्षः इति। नाम केनचित् उपाधिना ब्रह्मैव जीवो भवति, जीवस्य अज्ञानं कल्पितं, अज्ञानम् अस्ति। तेन अज्ञानेन अत्र जीवरूप जीवम् अवच्छिद्य क्रियते इति कृत्वा अवच्छेदकवादः इति तेषां पक्षः। अवच्छेदकजीववादः, जीव अज्ञानवादः इति तेषां पक्षः। अत्र तु भगवता भाष्यकृत आरम्भणाधिकरणे एका पद्धतिः आश्रिता। किमिति नाम, प्रथमं वैशेषिकः, अनन्तरं तत् खण्डनम् अद्वैतिना, जीवज्ञानवादेन भास्करवादेन यादवप्रकाशेन, अन्ते च जरदद्वैतिना तत्सर्वं खण्डनं, ब्रह्मज्ञानवादिना खण्डनं कृतम्। अनन्तरं च ब्रह्मज्ञानवादिनः खण्डनं वैशेषिकेन क्रियते, वैशेषिकखण्डनं भाष्यकृतः क्रियते। एवं रीत्या भवति तत्र। अतः ब्रह्मज्ञानवाद एव जरदद्वैती इत्युच्यते। अतः तेषां पक्ष एव अत्र आदृतः, यदा तेषां खण्डनेनैव सर्वं खण्डितं भवति इति। तत्रापि कारणं कोतिमङ्गलं स्वामिवर्यैः एवम् अभिहितं तत्त्वमुत्ताकलापव्याख्याने। अत्र जीवज्ञानवादपक्षः भास्करवादवत् अस्ति। भास्करेण भेदाभेदवादः अङ्गीकृतः, तेन औपाधिकभेदवादः अङ्गीकृतः। अतः तत्र यदा भवति तदा अत्रापि इति, नाम उपाधिः सत्यः इति अङ्गीकृतः भास्करपक्षे। परन्तु जीवज्ञानवादपक्षे तु सत्यः न, मिथ्या एव, उपाधिः मिथ्या एव भवति। अतः तत्र भेदः भवति, परन्तु खण्डनं तु उभयत्र समानम्। अतः जरदद्वैतिखण्डनं ब्रह्मज्ञानवादखण्डनमेव प्राप्तावसरम्। अतः तदर्थम् अत्र भगवता भाष्यकृत परं ब्रह्मैव अज्ञम् इति आरब्धम्। परं ब्रह्मैव अज्ञम्
भ्रमपरिगतम् अज्ञं तेन च अज्ञानेन भ्रमपरिगतं भवति इत्युच्यते। अत्र ब्रह्म संसरति इत्यर्थः। भ्रमपरिगतं संसरति एवञ्च ब्रह्मैव संसरति ब्रह्मण एव जीवत्वम् अतः जीवः संसरति इति चेत् ब्रह्मैव संसरति इत्यर्थः। संसारः ब्रह्मण एव अत्र उक्तः भवति। अत्र अयं विशेषः परं ब्रह्मैव इति एवकारः उक्तः। किमर्थम् एवकारः इति चेत् विरोधद्योतनार्थं। सिद्धान्ते ब्रह्म तु ज्ञानैकस्वरूपमिति भवदेव अङ्गीकृतम्। ज्ञानैकस्वरूपं ब्रह्म ज्ञानमेव ब्रह्म इत्यङ्गीकृतम्। तत्र अज्ञानेन ब्रह्मस्वरूपं तिरस्कृतम् इति भवता उच्यते खलु। तद् विरोधाय एव भवति नैव तद्घटते। एतन्निरूपणार्थं परं ब्रह्मैव अज्ञम् इति निराससंक्षेपः क्रियते। ब्रह्मपद्यतं संसरति परं तत् परं नाम उत्कृष्टम् इत्यर्थः। उत्कृष्टं ब्रह्मतत्त्वम् अज्ञानेन भ्रमितं भवति इत्युच्यते। अतः विरोधः अज्ञम् इत्युक्तम्। अनन्तरं संसरति इत्युक्तम्। एतावत्पर्यन्तं शाङ्करपक्षः अनुदितः। तदनन्तरं तत् परं ब्रह्मैव पर उपाद्या आलीढम् उपाधिना इत्यर्थः। उपाधिना आलीढम् सम्बद्धम् इत्यर्थः। उपाधिना सम्बद्धं भवति ब्रह्म उपाधिना सम्बद्धम् अत एव जीवत्वं भवति इत्युच्यते अत्र। अतः विवशं भवति। विवशं नाम स्ववशं नास्ति विवशं कर्मवशं भवति। ब्रह्मैव कर्मवश्यं भवति इत्यर्थः। एवञ्च विवशम् एतावत्पर्यन्तं भास्करपक्षः अनुदितः। भास्करपक्षः अत्र अनुदितः भवति। परोपाद्यालीढं तत् विवशम् इति। तदनन्तरम् अशुभास्पदमिति अशुभस्य आस्पदमिति इति। अशुभस्य आस्पदम् अशुभं नाम किम्? इदं शरीरमेव। ब्रह्मैव खलु ब्रह्मैव देहः नाम समुद्रपेणतरङ्गन्यायः अङ्गीकृतः यादवप्रकाशैः। अतः यादवप्रकाशपक्षः अत्र अनुद्यते। अत्र यादवप्रकाशपक्षे समुद्रपेणतरङ्गन्यायः अङ्गीकृतः। एकस्मिन्नेव समुद्रे समुद्रम् इति व्यवहारः फेनं फेनत्वं बुद्बुदत्वं तरङ्गत्वं सर्वं तत्र अस्ति। सर्वं मिलित्वा समुद्रशब्देन व्यवहारः। एवम् अत्रापि ब्रह्मैव जीवः ब्रह्मैव देहः अचेतनं सर्वं ब्रह्मैव सर्वं सत्यमिति अङ्गीक्रियते। सर्वं सत्यं यादवप्रकाशपक्षे। तर्हि ब्रह्मैव जीवः ब्रह्मैव अचेतनमपि एवं सर्वमपि ब्रह्मैव भवति इति उच्यते चेत् अशुभास्पदत्वं भवति इत्युच्यते। अशुभास्पदत्वं भवति चेत् ब्रह्मणः अशुभास्पदत्वम् इति अङ्गीकृतं तेन। यतः एतेन एतत् त्रयमपि अत्र अनुदितं भवति मतं। त्रयमपि मतम् अनुदितं नाम ब्रह्म अज्ञानवादः एवं भेदाभेद उपाधिवादः उपहितब्रह्मवादः अनन्तरं शक्तिवादः इत्युच्यते। नाम ब्रह्म एकमेव ब्रह्मणः ईश्वरशक्तिः जीवशक्तिः अचेतनशक्तिः यदि शक्तित्रयम् उक्तं भवति इत्युच्यते। वेदान्तदीपे भगवता भाष्यकृत तत्र अभिहितं भवति। अतः शक्तित्रयम् अङ्गीकृतम्। एवञ्च एतत् शक्तित्रयमपि एकस्मिन्नेव ब्रह्मणि निरूढं भवति यदि शक्तिवादः इति।
एतत् त्रयमपि मतम् अत्र अनूदितं भवति इति पूर्वार्धेन मतत्रय प्रतिपादनं। तदनन्तरं तन्निरूपणं श्रुतिन्याय अपेतम्। तत्र श्रुतिरपि प्रमाणं न भवितुमर्हति। न्यायोपि, न्यायो नाम युक्तिवादः, तर्कः, तर्कोपि नैव प्रमाणं भवितुमर्हति। अतः श्रुतिन्याय अपेतं तत्। परन्तु जगति विततं भवति। जगति विततं मोहनमिदं जगति विततं भवति इत्युच्यते। विततं नाम सर्वत्र विस्तृतं भवति, मोहनमेव तत्, सर्वैः मोहितं। कुतः? एतत् बौद्धवादवत्। अतः यदा बुद्धेन भगवानेव बुद्धावतारं स्वीकृत्य सर्वमोहनार्थं बौद्धमतं प्रसारितवान् यदि सात्वतसंहितादिषु अभिहितं भवति। एतत् लोक निर्वाहार्थं, लोक भ्रम उत्थापनार्थं। परन्तु एते तु कुदृष्टयः भवन्ति। कुदृष्टयः इति कृत्वा श्रुतिन्यायापेतमेव विततं मोहनं कुर्वन्ति इत्युच्यते। श्रुतिन्यायापेतं जगति विततं मोहनमिदम्, इदं मोहनं भवति। परन्तु इदं तमः नाम ज्ञानान्धकाररूप तमः, नाम तमः येन अपास्तं भवति। अपन्नतिः कृता तमसः, ज्ञानान्धकाररूप तमसः अपन्नतिः कृता। केन कृतं? भगवता यामुनमुनिना कृतम्। अतः स हि विजयते यामुनमुनिः इत्युच्यते। भगवान् यामुनमुनिः अत्र सिद्धित्रयाख्येन ग्रन्थसमुदायेन एवम् आगमप्रामाण्येन एवं पुरुषनिर्णयेन स्तोत्ररत्नेन चतुश्लोक्या च सर्वमपि वस्तुजातं यथार्थम्। एतत् सर्वं भगवन्नादमुनिभिः यद्यद् निरूपितं न्यायतत्त्वे तत्सर्वम् अत्र सङ्गृहीतम्। तदेव अस्मद् भगवद् भाष्यकारैरपि सङ्गृह्यते इति कृत्वा अत्र स हि विजयते यामुनमुनिः इत्युच्यते। यामुनमुनिः अत्र विजयते इति। एतादृश ग्रन्थ श्लोकद्वयेन प्रथमं भगवन्मङ्गलम् अनन्तरम् आचार्यमङ्गलम् एतद्वयमपि अत्र अनुष्ठितं भवति, अनुसन्धितं भवति। अनेन स्वसिद्धान्तः एवं परतत्त्वं परमतं तन्निरासश्च सङ्ग्रहेण उक्तो भवति। अयमेव विषयः अस्मिन् ग्रन्थे विस्तरेण प्रतिपाद्यते इत्येवं विषयः अत्र सङ्गृहीतः। तदुपरि अत्र गम्यते कियत्कालं वक्तुं शक्यते? आचार्याः मध्ये भवदर्थं 10 निमेषः विरामः। विरामानन्तरं पुनः कक्षा भविष्यति। अधुना विरामः भवतु वा? विरामः भवतु। 10 निमेषपर्यन्तं विरामं स्वीकृत्य पुनः 4:15 वयम् अत्र प्राप्नुमः। कदा कियत्कालं? सपादचतुर्वादने। सपादचतुर्वादने समापनीयं। सरि, सपादचतुर्वादने पुनः कक्ष्या। अधुना विरामः। कक्ष्या पञ्चवादने समाप्तिर्वा? अधुना 5 समाप्तिः। सरि, यतोहि 10 निमेषपर्यन्तं प्रश्नावकाशः अपि भवति। सरि, आचार्य अस्तु। अधुना विरामं स्वीक्रियते। स्वीकृत्य आगन्तुं शक्यते सर्वैः।